अन्यः प्रश्नः अस्ति? कस्य अर्थः? अपदम् इत्युक्ते पदभिन्नं। यत् पदं नास्ति, न पदम् इति अपदं भवति खलु। कुत्र एतद् आगतम्? आम्, सुप्तिगन्तं पदम्। और पदभिन्नम् अपदं, न पदम् अपदम्। यत् सुबन्तं तिङन्तं च नास्ति तत् अपदम्। अस्तु। गोः अत्र नास्ति अपदम्। कुत्र उक्तं मया? मया उक्तं वा? इदानीम् अपदम् इत्यस्य उदाहरणम् आयास्यति। गवि इति प्रत्युदाहरणम् अस्ति। कस्य? अवङ्गस्फोटायनस्य। गवि। अस्तु। गवि इत्यत्र किं भवति पश्यामः चेत् ङि विभक्तिः अस्ति। गो शब्दात् ङि विभक्तिः अस्ति। इत्युक्ते ङि प्रत्ययः अस्ति। सप्तम एकवचनम् अस्ति खलु। तर्हि अत्र इदानीम् एतत् सुप् प्रत्ययः अयम्। एतत् गो शब्दः, अयं गो शब्दः पदं नास्ति इदानीम्। अस्तु, अपि तु अपदम् अस्ति अयम्। इदानीं वक्तुं शक्यते। एतावता तु मया अपदस्य चर्चा पूर्वं कृतमासीत्, यत्र प्रत्युदाहरणं दत्तमासीत्, सर्वत्र विभाषा गो इत्यत्रापि प्रायः आगतमासीत्। तर्हि अत्र पश्यामः, एतत् अस्माभिः अवङ्गस्फोटायनस्य इति सूत्रं पठितं। तेन सूत्रेण किम् उच्यते? सामान्येन पदान्ते एङन्तस्य गो शब्दस्य अवङ्ग आदेशः भवति। उक्तमासीत् खलु। तर्हि अत्रापि गो शब्दः एङन्तः अस्ति, किन्तु यदि अत्र लिखितं पदान्ते किम् इति मया उक्तं खलु। यदा पदान्ते किं, पदान्तस्य किं प्रयोजनम्, एवं जिज्ञासां कृत्वा यदा उदाहरणं दीयते तदा तदुदाहरणं किम् उच्यते? प्रत्युदाहरणम् उच्यते। यदा सूत्रस्य पदानां प्रयोजनं वर्णयन् उदाहरणं दर्शयति तदा तदुदाहरणं प्रायः प्रत्युदाहरणं भवति। तर्हि अत्र पृच्छन्ति पदान्ते किम् अवङ्गस्फोटायनस्य इति सूत्रस्य अर्थः कृतः भवता। पदान्ते एङन्तस्य गो शब्दस्य अवङ्ग भवति, अवङ्गादेशः भवति। कदा? अचि परे। तर्हि अत्र ङकारस्य इति संज्ञा भवति, पुनः इकारः अवशिष्यते। तर्हि गो शब्दात् अच् परे अस्ति खलु। अच् परे अस्ति। अस्तु, गो शब्दात् अच् परे वर्तते। तर्हि अत्र यदि वयं केवलं वदिष्यामः एङन्तस्य गो शब्दस्य अवङ्ग भवति, तर्हि अयं गो शब्दः एङन्तः अस्ति खलु। अस्ति खलु। अन्येपि अवधानं कुर्युः। गो शब्दः एङन्तः अस्ति, किन्तु अत्र किं वर्तते? अयं गो शब्दः पदान्तः नास्ति। नास्ति खलु। यतोहि इदानीं पदकार्यं जायमानम् अस्ति। प्रकृतिप्रत्यययोः कार्यं क्रियते अस्माभिः। अतः अयं गो शब्दः पदान्तः नास्ति। अतः अत्र अवङ्ग आदेशः न भविष्यति। अवङ्गादेशः न भविष्यति चेत् यत् प्राप्तम् उत्सर्गतया तत् भविष्यति सामान्येन। तर्हि अत्र पश्यामः, अत्र कस्य प्राप्तिः अस्ति? कः सन्धिः भवितुम् अर्हति अत्र? आम्, किमर्थम्? आम्, वदन्तु शेखर्जी। गवि इति पदम् आगतमस्ति। एतत् गवि इति अवङ्गस्फोटस्य सूत्रस्य तत्र यत्र पदं भवति पदान्तं तत्र वर्तते। तत्रैव गो अग्रम् इत्यस्मिन् सन्धि मध्ये पदान्तमस्ति खलु। पदान्त गो शब्दः व्यपदेशीवत् भावेन गो स्वयमपि पदान्त गो शब्दः भवति। अस्ति खलु। चित्रगु इत्यत्र तु स्पष्टतया पदान्त गो शब्दः दृश्यते अस्माभिः, किन्तु गो अग्रं वदामः चेत् पदान्त गो शब्दः न दृश्यते। तत्र व्यपदेशीवत् भावेन अयमेव गो शब्दः पदान्त गो शब्दः अस्ति इति अवगन्तव्यम्। अस्तु, अन्यः प्रश्नः अस्ति? आं भगिनी, इतोपि एकमस्ति।
पूर्वम् एतत् चर्चयामः, पुनः प्रश्नं पृच्छन्तु, एतत् चर्चयामः, इदानीं समापयामः। अस्तु, तर्हि अवङ्गस्फोटायनस्य इत्यत्र पदान्तग्रहणस्य प्रयोजनं वदन्ति आचार्याः। गवि इत्यत्र अवङ्गादेशाभावः। किमर्थं चेत् गो इति शब्दः अत्र पदान्तः नास्ति, अतः गो इ इति दशायाम् अत्र अयादिसन्धि कृते सति एचो याव याव इत्यनेन ओकारस्य स्थाने किं भविष्यति? कः आदेशः भविष्यति वदन्तु? अवादेशः। अवादेशः। पुनः इ मेलयामः चेत् गवि। एवं प्रकारेण गवि इति रूपं निष्पद्यते। अत्र अवङ्गादेशः न भवति इत्येव वक्तव्यम्। इदानीं पृच्छन्तु। भगिनी, अतः सवर्णदीर्घः तत्र अतः सवर्णे इति परे पूर्वप्रयोगो एकादेशः स्यात् अस्ति। दीर्घ एकादेशः। सवर्णेऽपि परे किमर्थम् अच् इति आगतम्? अकः इत्येव किमर्थं न आगतम्? इत्युक्ते मया एतत् पूर्वमपि चर्चितम् आसीत् अस्माभिः। आद्गुण इत्यत्र एक इत्येव किमर्थं नोक्तं चेत् वैयाकरणानाम् एका शैली अस्ति अल्पशब्देषु अधिकं वक्तुं। तर्हि सूत्रशैली या अस्ति, सूत्रं तथा कृतम् अस्ति यत् बहु अल्पम् उक्त्वा महान् शास्त्रं साधनीयम् अस्ति। अतः अच् पदस्य उपरिष्टात् इको यणचि इत्यतः सर्वत्र अनुवृत्तिः जायमाना अस्ति, वयं दृष्टवन्तः एव। तर्हि एतदेव अच् पदम् अनुवर्तते। पुनः तत्र संकोचः भवति। सर्वेषाम् अचां सवर्णत्वम् अक प्रत्याहारेण न भवति, अतः यस्य भवति स एव आगच्छति। अस्तु अग्रे चलामः इदानीं। तर्हि एतत् अवङ्गस्फोटायनस्य इति सूत्रम् अस्माकं जातम्। अद्य भिन्नः विषयः इत्युक्ते भिन्नः विषयः न वक्तुं शक्यते, किन्तु सूत्रं भिन्नम् अस्ति। इन्द्रे च किं सूत्रम् अस्ति? इन्द्रे च अत्र सूत्रे पदद्वयमेव वर्तते। इन्द्रे इति सप्तम्यन्तं पदमस्ति, च इति अव्ययपदं वर्तते, किन्तु अत्र एङपदान्तादति इति सूत्रम् अस्माभिः पठितम्। एङपदान्तादति इत्यतः एङः इति पदम् अनुवर्तते। अत्र पदान्तस्य अनुवृत्तिः नायाति। अस्तु, एङ इति पदम् अनुवर्तते। पुनः अस्ति सर्वत्र विभाषा गोः। सर्वत्र विभाषा गोः। इतः गोः इति शब्दः अनुवर्तते। अस्तु, एङः इति पदं, पुनः गोः इति पदं, पुनः इन्द्रे अस्ति, पुनः चकारः वर्तते। अत्र चकारात् पश्यन्तु अवङ्गस्फोटायनस्य इति सूत्रमस्ति। अस्य सूत्रस्य संख्या अत्र दत्ता। षष्ठमाध्यायस्य प्रथमपादस्य 123तमं सूत्रम्। अस्तु, तर्हि द्वितीयम् इन्द्रे च यदस्ति साक्षात् परं भवति। साक्षात् अवङ्गस्फोटायनस्य इति सूत्रानन्तरम् इन्द्रे च इति सूत्रं वर्तते। अतः अत्र चकारात् अवङ्गस्फोटायनस्य इत्यतः अवङ्ग इत्यस्य ग्रहणं भविष्यति। अस्तु, चकारग्रहणकारणेन अवङ्गस्फोटायनस्य। अस्तु, इतः अवङ्ग इति पदम् आगच्छति। एवं प्रकारेण अस्माकं पार्श्वे पञ्चपदानि सन्ति। इदानीम् एतत् मार्जयामि, एतच्च मार्जयामि, पुनः एतत् मार्जयामि। अस्तु, इदानीं पश्यामः चेत् एङः, पुनः गोः, अवङ्ग, पुनः इन्द्रे च, एतानि पदानि सन्ति अस्माकं पार्श्वे। इदानीम् अवङ्ग इति आदेशः वर्तते खलु? एतत् आदेशबोधकं पदमस्ति, अवङ्गस्फोटायनस्य इत्यतः आगतम्। पुनः गोः इति षष्ठ्यन्तं रूपम्, पुनः एतदपि षष्ठ्यन्तम् अस्ति। अतः द्वयोः विशेषणभावः भवति। अयम् एङ् शब्दः, एङ् इति पदं विशेषणं भवति। कस्य? गोः इत्यस्य। अस्तु, तर्हि विशेषणम् इत्युक्ते विशेषणं भवति तर्हि येन विधिस्तदन्तस्य इति सूत्रम् अस्माभिः चर्चितम्।
विशेषणं कस्य बोधं कारयति? विशेषणपदं तदन्तस्य बोधकं भवति। अस्तु, तर्हि एङ इति विशेषणम् अस्ति चेत् एङन्तस्य इत्यर्थः आयास्यति अस्य एङन्तस्य एङन्तस्य। पुनः गोः अस्ति इत्युक्ते गोशब्दस्य, अस्य कृते वक्तुं शक्यते गोशब्दस्य। अस्तु, एङन्तस्य गोशब्दस्य किं भवति? अवङ्ग आदेशः भवति। अस्तु, अवङ्ग आदेशः भवति कदा? इन्द्रे। इन्द्रे इत्युक्ते सप्तमी वर्तते अत्र, अतः अस्य कः अर्थः भविष्यति? इन्द्रे, इन्द्रे परे इति वक्तुं शक्यते, अतः इन्द्रे परे इति अस्य अर्थः भवति। एवं प्रकारेण एङन्तस्य गोशब्दस्य इन्द्रे परे अवङ्ग आदेशः भवति इति इन्द्रे च इति सूत्रस्य अर्थः अत्र आगच्छति। अस्तु, तर्हि अत्र परिस्थितिं पश्यामः। एङन्तस्य गोशब्दस्य अयं गोशब्दः कीदृशः भवतु? तर्हि एङन्तः भवतु, एङन्तः भवतु। पुनः अस्मात् परे इन्द्र भवतु। अस्तु, इन्द्रे परे इति उक्तं, तर्हि किं भविष्यति? अवङ्ग आदेशः भवति। पुनः अवङ्ग आदेशः ङित् अस्ति, गोशब्दस्य अवङ्ग आदेशः अस्ति खलु? एङन्त गोशब्दस्य अवङ्ग इति उक्तं, तर्हि गोशब्दस्य अवङ्ग उक्तमस्ति। तर्हि अवङ्ग इति कीदृशः आदेशः अस्ति? अनेकाल अनेकाल अस्ति, तर्हि किं सूत्रं प्राप्नोति अत्र? अस्तु, किन्तु तस्य बाधनाय पुनः अवङ्ग इति कीदृशः अस्ति? अनेकाल अपि अस्ति, पुनः कीदृशः आदेशः अस्ति अयम्? ङित् आदेशः अस्ति। अस्तु, तर्हि अनेकालशित सर्वस्य इति सूत्रं प्रवाद्य किं सूत्रम् अत्र आगच्छति? ङिच्। तेन किम् उच्यते? यत् ङित् अनेकाल अपि अन्त्यस्यैव भवति। अस्तु, तर्हि गोशब्दस्य अन्ते यः ओकारः अत्र अवङ्ग भविष्यति। पश्यामः, ग पुनः अवङ्ग पुनः इन्द्र। अस्तु, एवं जातं। पुनः तद्वत् पूर्ववत् एव नकारस्य इति संज्ञा केन सूत्रेण? शीघ्रं वदन्तु। हलन्तम् इत्यनेन। पुनः इति संज्ञानन्तरं तस्य लोपः इत्यनेन लोप अवशिष्यते, गव जातम्। अस्तु, गव। पुनः किम् अस्ति? इन्द्र। इन्द्रः वा कुर्वन्तु, चिन्ता नास्ति। अस्तु, तर्हि अत्र पुनः किं कार्यं प्राप्नोति? अकारानन्तरम् इकारः, आम्, गुणः प्राप्नोति। केन सूत्रेण? आद्गुणः। तर्हि किं भविष्यति? अत्र अकारः गुणकार्यद्वयोः स्थाने एकादेशः भवति, अतः एकारः गवेन्द्रः। अस्तु, गव पुनः इन्द्रः। मेलयामः चेत् गवेन्द्रः इति रूपं भवति। सम्यक् खलु? गवेन्द्रः इति रूपं भवति। इदानीं पुस्तकं पश्यामः किञ्चित्। अत्र किम् अर्थं दत्तम्? अत्र सामान्येन बहु स्पष्टं कृत्वा न लिखितम् अस्ति। इन्द्रे च इति सूत्रं लिखितं, पुनः गोरवङ्ग स्याद् इन्द्रे। अस्तु, गोरवङ्ग स्याद् इन्द्रे एतद् आयाति, किन्तु एङपदान्तादति इत्यनेन एङ इत्यस्यापि अनुवृत्तिः अस्ति अत्र, अतः एङन्त गोशब्दस्यैव इन्द्रे परे अवङ्ग आदेशः भवति। अस्तु, पुनः अस्य उदाहरणं दत्तं गवेन्द्रः इति। एतत् उदाहरणम् अस्माभिः दृष्टम्। अस्तु, पुनः अग्रिमं सूत्रम् अस्ति। एतत् प्लुत संज्ञाविधायकं सूत्रम् अस्ति इति वक्तुं शक्यते। एतत् किं जातम्? अवङ्ग आदेशविधायकम् अस्माभिः सूत्रद्वयं पठितम् इदानीम्। अवङ्गस्फोटायनस्य पुनः इन्द्रे च इत्युक्ते इन्द्रशब्दे परे अपि गोशब्दस्य अवङ्ग आदेशः भवति।
पुनः पदान्त एङन्त भो शब्दस्य अचि परे सामान्येन अपि अवङ्ग आदेशः भवति। अस्तु, पुनः सूत्रमस्ति दूरात् धूते च। किं सूत्रमस्ति? दूरात् धूते च। अत्र पदत्रयमस्ति, दूरात् धूते च। दूरात् पुनः भूते, दूरात् इति वर्तते, पुनः भूते, पुनः च, दूरात् भूते च। भूते इत्युक्ते आभूते इत्यर्थः, आह्वानार्थः। एतत् अस्ति, पश्यामः, दूरात् इति पञ्चम्यन्तं पदं वर्तते, पुनः भूते इति सप्तम्यन्तं पदमस्ति, च इति अव्ययपदं वर्तते। अस्तु, तर्हि अत्र पुनः एकम् अधिकारसूत्रम् अस्ति। इतः पूर्वम् एकम् अधिकारसूत्रम् अस्ति, वाक्यस्य टेः प्लुत उदात्तः। वाक्यस्य टेः प्लुत उदात्तः। किं सूत्रमस्ति? वाक्यस्य टेः प्लुत उदात्तः इति सूत्रमस्ति। अस्य अधिकारः आगच्छति अत्र। कुत्र आगच्छति? दूरात् धूते च इत्यत्र, अस्मिन् सूत्रे। अस्य संख्यां पश्यामः चेत् वाक्यस्य टेः प्लुत उदात्तः इति पूर्वम् अस्ति, पुनः दूरात् धूते च इति अनन्तरं वर्तते। एतस्य अष्टाध्यायी संख्या अस्माभिः द्रष्टुं शक्या। अस्य अधिकारः आगच्छति, पुनः दूरात् धूते च इत्यत्रापि सम्बध्यते। तर्हि वाक्यस्य टेः प्लुत इति पदत्रयस्य इतः सम्बन्धः अत्र आगच्छति। उदात्त इत्यस्यापि आगच्छेत्, किन्तु इदानीं प्रयोजनं वाक्यस्य टेः प्लुत अस्ति। एतस्य विचारः अनन्तरं करिष्यते। अस्तु, वाक्यस्य टेः प्लुत इति आगच्छति, पुनः दूरात् भूते च। तर्हि अत्र अस्माकं पार्श्वे एकं स्वरूपम् आगच्छति। एतानि पदानि सन्ति, दूरात् भूते, पुनः दूरात् भूते, वाक्यस्य टेः प्लुत, पुनः चकारः वर्तते। अस्तु, अत्र एतस्य सामान्येन अयम् अर्थः भवति, वाक्यस्य इति षष्ठ्यन्तं पदं टेः इति टी संज्ञकस्य, टी संज्ञा अस्माभिः पठिता खलु। टी संज्ञा केन सूत्रेण क्रियते? अचोन्त्यादिति इति सूत्रेण। अस्तु, तर्हि अचां मध्ये यः अन्त्यः अच् भवति स आदिर्यस्य, तस्य टी संज्ञा क्रियते अचोन्त्यादिति इत्यनेन। अतः अस्यैव टी इत्यस्य विषये इयं प्लुत संज्ञा अस्ति। एतत् दूरात् धूते च इति संज्ञासूत्रमस्ति, एतत् च प्लुत संज्ञां करोति। अत्र प्लुत इति पदं संज्ञापदम् अस्ति। अस्तु, संज्ञापदं किं? प्लुत इति पदमस्ति। पुनः संज्ञे किम् अस्ति? अत्र पश्यामः चेत् वाक्यस्य टेः प्लुत संज्ञा क्रियते। तर्हि वाक्यस्य टी या अस्ति, वाक्यस्य टी भागः, वाक्यम् अस्माभिः ज्ञायते पदसमूहः वाक्यं, पुनः टी इत्यस्य वाक्ये यः टी भागः भविष्यति तस्य प्लुत संज्ञा क्रियते। किन्तु अयं वाक्यः कीदृशः भवेत् इति चेत् दूरात् हूते यद् वाक्यम् इति आयाति। इत्युक्ते दूरात् तु वयं जानीमः, दूरात् समीपतः इति वयं जानीमः। अतः दूरात् इति दूरतः, पुनः हूते, हूते इति यदस्ति आह्वाने, आह्वाने अथवा दूरात् आह्वानं कुर्मः चेत् तत् आह्वानं किमुच्यते? सम्बोधनम् उच्यते खलु। सम्बोधनम् अभिमुखीकरणम्। अतः दूरात् वयम् आह्वानं कुर्मः कस्यचित्, तर्हि अभिमुखीकरणं भवति। अतः दूरात् हूते यद् उक्तं, दूरात् आहूते इत्यर्थे सम्बोधने इति वक्तुं शक्यते। अस्य स्थाने किं वक्तुं शक्यते?
एवं वदामः तर्हि दूरात् सम्बोधने यद् वाक्यं हे कृष्ण इति वाक्यस्वरूपं भवति खलु तर्हि सम्बोधनं यत् क्रियते तत्र वाक्यस्य यः टी भागः भवति तस्य प्लुत संज्ञा अनेन क्रियते पुनः एतस्य उदाहरणं पश्यामः पुनः किम् अस्ति व्याकरणशास्त्रे या कापि संज्ञा क्रियते तत्र एका पंक्ति अस्ति या संज्ञा सा फलवती इत्युक्ते कस्य काचित् संज्ञा कृता चेत् तस्याः किमपि फलम् अवश्यम् एव भवति निरर्थक संज्ञा अत्र नास्ति एव व्याकरणशास्त्रे अतः प्लुत संज्ञा क्रियते चेत् तस्यापि फलम् अस्ति अनन्तरं वयं द्रक्ष्यामः तर्हि एतत् आगतम् इदानीं दूरात् संबोधने अस्य अर्थं पश्यामः दूरात् धूते च इति लिखितं पुनः दूरात् संबोधने वाक्यस्य तेः प्लुतो वा इति लिखितं वा इत्युक्ते विकल्पेन टी भागस्य प्लुत संज्ञा भवति प्लुत संज्ञा विकल्पेन भवति एतत् वा इति पदं यद्यपि प्रायः क्वचिदपि नानुवर्तते किन्तु एतस्य कृते टीकासु हेतुः प्रदत्तमस्ति यत् पतञ्जलि मुनिः महाभाष्यकारः यः अस्ति तेन सम्पूर्णस्यापि प्लुत विधायकस्य शास्त्रस्य वैकल्पिकत्वम् उक्तं वर्तते अतः अत्र वा इति पदं सम्पद्यते इत्युक्ते प्लुत संज्ञा यत्र कुत्रापि भवति तद् विकल्पेन भवति अत्रापि वैकल्पिकी प्लुत संज्ञा अस्तु अतः वा इति पदं सम्बध्यते कुतः व्याख्यानादिभिः अस्तु तर्हि वाक्यस्य तेः प्लुत संज्ञा क्रियते कीदृशस्य वाक्यस्य दूरात् संबोधने यद् वाक्यं तस्य अस्तु इति सूत्रार्थः आगच्छति दूरात् धूते च इत्यस्य स्पष्टं खलु यथा अत्र उदाहरणम् अस्माभिः द्रष्टुं शक्यते अत्र पश्यामः आगच्छ कृष्ण इति अस्ति आगच्छ कृष्ण कृष्ण क्वचित् दूरे तिष्ठति वयम् आह्वानं कुर्मः कृष्ण आगच्छ तर्हि यदा वदामः आगच्छ कृष्ण अस्तु तर्हि एतत् वाक्यम् अस्ति अत्र टी भागः कः अत्र टी संज्ञा कस्य वाक्ये कृष्ण इत्यस्य टी संज्ञा भविष्यति वा अथवा कृष्ण इत्यत्र कस्यापि इत्युक्ते पश्यन्तु टी संज्ञा कस्य भवति अचां मध्ये य अन्त्य तर्हि वाक्ये टी संज्ञा द्रष्टव्या चेत् वाक्ये अच् पश्यामः पूर्वं मया उक्तम् आसीत् खलु पूर्वम् अच् द्रष्टव्यं ततः परम् अन्त्य अच् द्रष्टव्यः पुनः अन्त्यादि द्रष्टव्यः इत्येवम् अस्माभिः चर्चितमासीत् खलु तदानीम् अतः पूर्वं वाक्यस्य टेः द्रष्टव्यः खलु वाक्यस्य टी द्रष्टव्या अस्माभिः तर्हि वाक्ये अच् कः अस्ति पश्यन्तु ग अ पुनः च अ आगच्छ इत्यस्य एतत् जातं पुनः कृष्ण इत्यस्य कुर्मः चेत् क तर्हि पुनः श पुनः णकारः अस्ति पुनः अकारः अस्ति तर्हि अत्र अचां मध्ये अन्त्यः अच् द्रष्टव्यः पूर्वं तर्हि अन्त्यः अच् कः अस्ति णकारोत्तर अकारः अतः अचां मध्ये अच्षु यः अन्त्यः अच् अस्ति अस्तु सः आदिर्यस्य अयम् अकारः कस्य आदौ अस्ति स्वस्य आदौ कथं व्यपदेशवद् भावेन अस्तु तर्हि अत्र टी संज्ञा कस्य भविष्यति अकारस्य भविष्यति अस्तु तर्हि णकारोत्तर अकारस्य एवं प्रकारेण वाक्ये टी द्रष्टव्यम् अस्तु तर्हि णकारोत्तर अकारस्य टी संज्ञा अस्ति अतः अयम् अकारः अत्र टी वर्तते तर्हि किम् उक्तं दूरात् हूते इत्युक्ते दूरात् सम्बोधने एतद् वाक्यम् अस्ति खलु कृष्णः क्वचित् दूरे तिष्ठति वयम् आह्वानं कुर्मः अतः दूरात् सम्बोधने एतद् वाक्यम्
पुनः दूरात् सम्बोधने यद् वाक्यं किमुक्तं दूरादूते च इत्यनेन यद् वाक्यं तस्य टी किं भवति प्लुत संज्ञकं भवति एतत् टी अपि अस्ति पुनः अस्य का संज्ञा करिष्यते प्लुत संज्ञा करिष्यते अयं प्लुत भवति इत्युक्ते प्लुत विधानं क्रियते एवं वदामः चेत् प्लुत विधानं क्रियते अस्य प्लुत संज्ञा नास्ति अपि तु अस्य प्लुतत्वं विधीयते इत्युक्ते अयं टी पुनः प्लुत भवति तर्हि अकारस्य प्लुत रूपं किं वयम् एतत् लेखितुं शक्नुमः खलु एवं प्लुत लिख्यते खलु मात्रात्रयं युज्यते अग्रे एतद् वयं जानीमः तर्हि दूरात् सम्बोधने यद् वाक्यं तस्य टेः प्लुत संज्ञा भविष्यति किन्तु एषा प्लुतत्वं भवति इत्युक्ते प्लुत संज्ञा न भवति इति मा वदन्तु प्लुतत्वं भवति अतः किन्तु एतत् प्लुतत्वं विकल्पेन भवति अतः एकस्मिन् पक्षे प्लुत भविष्यति एकस्मिन् पक्षे च एवम् एव एतत् तिष्ठति अस्तु तर्हि यदा प्लुत भवति तदा वाक्यम् अस्माकं भवति आगच्छ कृष्ण एवं लेखिष्यते एतत् अस्तु तर्हि एतत् कथम् उच्चार्यते आगच्छ कृष्ण पुनः अयम् उच्चार्यते आगच्छ कृष्ण अस्तु मात्रात्रयम् अत्र भवति प्लुतस्य तर्हि अत्र प्लुतत्वं क्रियते अस्य प्लुतत्वं विधीयते दूरात् धूते च इत्यनेन पुनः अस्य प्लुतविधानस्य किं कार्यमस्ति इति अग्रे वदन्ति प्लुत प्रगृह्य अचिनित्यं किम् उच्यते प्लुत प्रगृह्य अचिनित्यं प्लुत प्रगृह्य अचिनित्यम् अस्तु अनेन सूत्रेण प्रकृतिभावः क्रियते किं क्रियते प्रकृतिभावः क्रियते किन्तु कदा क्रियते यदा प्लुत इत्यतः परे पुनः अथवा प्रगृह्य संज्ञया परे यदा अच भवति तदा प्रकृतिभावः क्रियते सामान्येन पश्यामः पुनः अस्य विविक्तार्थं द्रक्ष्यामः वयम् इदानीमेव तर्हि पश्यन्तु आगच्छ कृष्ण इति अस्ति पुनः वक्तव्यम् अस्ति अत्र इति पदं वर्तते अत्र उदाहरणं दत्तम् अस्माकम् अत्र गौश्चरति इति वाक्यम् अस्ति अग्रे पश्यन्तु तर्हि प्लुतानन्तरं किमिति अत्र पदमस्ति किमर्थं नास्ति अव्ययपदं नास्ति भवति यदि पदं नास्ति चेत् तस्य प्रयोगः कर्तुमेव न शक्यते अव्ययेषु अपि सुविभक्ते तु आगच्छत्येव पुनः तस्य लुक् भवति सा भिन्ना कथा किन्तु एतस्य पदत्वं तु भवत्येव यदि पदं नास्ति चेत् अव्ययानां प्रयोगः एव अशक्यः व्याकरणशास्त्रे एतत् पदम् अस्ति अस्तु आगच्छ कृष्ण अस्ति पुनः अत्र इति वर्तते तर्हि प्लुत संज्ञकानन्तरं यदा अच भवति पश्यन्तु इदानीम् एतस्य परिस्थिति अस्य अर्थं वयम् इदानीं द्रक्ष्यामः एतद् वदति प्लुत संज्ञकानन्तरं यदा अच भवति तर्हि प्रकृतिभावः भवति प्रकृतिभावः इत्युक्ते तद्वदेव तिष्ठति अतः आगच्छ कृष्ण अत्र यदा अच इति योजयामः अत्र अच अस्ति अत्र इत्यत्र अस्ति खलु अतः प्रकृतिभावः भवति इत्युक्ते तथावदेव तिष्ठति आगच्छ कृष्ण अत्र गौश्चरति अग्रे किमपि वदामः अत्र किमपि अस्ति अत्र किमपि नास्ति किमपि वदामः किन्तु अत्र अच वर्तते इत्यनेन प्रयोजनम् अस्माकं तर्हि आगच्छ कृष्ण अत्र एवम् एव एतद् भविष्यति अत्र परिवर्तनं नास्ति अस्तु अत्र प्रकृतिभावः भविष्यति किन्तु यस्मिन् पक्षे प्लुत संज्ञा नास्ति चेत् अत्र या सन्धिः प्राप्ता सा सन्धिः भवितुं शक्नोति अस्तु तर्हि आगच्छ कृष्ण अत्र इत्यत्र का सन्धिः भवितुं शक्नोति किं सन्धिकार्यम् आम् सवर्ण
आगच्छ आम् आगच्छ कृष्ण अत्र वदामः चेत् आगच्छ कृष्णात्र गौश्चरति इत्यपि वक्तुं शक्यते। पुनः एतस्य अर्थं पश्यामः। एतत् सन्धिविधायकं सूत्रमस्ति। एतावता स्पष्टं खलु? अस्तु, इतः पुनः एका कथा इतोपि आरप्स्यते, प्रगृह्यसंज्ञायाः कथा। पश्यन्तु, प्लुतप्रगृह्याः इति पदमस्ति, पुनः अचि इति पदं वर्तते, पुनः नित्यम् इति पदमस्ति। अस्तु, प्लुतप्रगृह्या इति समस्तं पदमस्ति। कीदृशं पदमस्ति? समस्तं पदमस्ति, किन्तु प्रथमा बहुवचनान्तं पदमिदम्। पुनः अचि इति पदम् अत्र का विभक्तिः वर्तते? सप्तमी विभक्तिः अस्ति। पुनः नित्यम् इति नित्यम्। अस्तु, प्रथमा एकवचनान्तमेव नित्यम् इति। अस्तु, द्वितीया एकवचनान्तम् अस्ति एवं नित्यः नित्यं नित्या एवं भवति नित्यम् इति। अस्तु, पश्यामः इदानीं प्लुतप्रगृह्या इति पदम् अत्र अवधानेन सावधानतया एतस्य स्पष्टीकरणम् अस्माभिः करणीयम्। यतोहि अत्र पदद्वयम् अस्ति, प्लुत इति प्रगृह्यश्च इति पदमस्ति। प्लुतश्च पुनः प्रगृह्याश्च इत्यपि वक्तुं शक्यते। इति प्लुतप्रगृह्याः। प्लुतश्च प्रगृह्यश्च, प्रगृह्याः बहवः सन्ति, प्रगृह्यसंज्ञकाः बहवः, अतः अत्र प्रगृह्याः इति कृत्वा समासः कृतः वर्तते। अस्तु, प्लुतश्च प्रगृह्याः च इति प्लुतप्रगृह्याः भवति। प्लुतप्रगृह्याः एतत् लिखामि, एतत् अत्र अस्ति एव। प्लुतश्च प्रगृह्याश्च इति प्लुतप्रगृह्याः। प्लुतत्वं कस्य भवति इति अस्माभिः दृष्टं खलु। एवं प्लुतसंज्ञा अस्माभिः पूर्वमपि पठितं। प्लुतसंज्ञा कस्य भवति? नहीं, प्लुतसंज्ञा विधायकं सूत्रं किम्? अस्माभिः एतत् संज्ञाप्रकरणे पठितमस्ति। ये पूर्वतः सन्ति ते वक्तुम् अर्हन्ति। वदन्तु। अस्माभिः एतत् अचाम् अष्टादश भेदा ऊकालो ह्रस्व दीर्घ प्लुतः, तेन प्लुतसंज्ञा क्रियते। कस्य? ऊकाल सदृशः उच्चारणकालः यस्य अचः, तस्य प्लुतसंज्ञा क्रियते। अतः प्लुतत्वं जातं चेत् अकारस्य स्थाने अस्माभिः इदानीं प्लुत कृतं खलु। इति दूराद्धूते च इति संज्ञासूत्रं नास्ति, क्षन्तव्या। एतत् प्लुतविधानं करोति दूराद्धूते च, यतोहि प्लुतसंज्ञाविधायकं तु तदेव सूत्रमस्ति। ऊकालो ह्रस्व दीर्घ प्लुतः इति। पुनः अत्र प्लुत क्रियते। प्लुत क्रियते चेत् ऊकालसदृशः कालः इत्यस्य भवति, अतः अस्य प्लुतत्वम्। पुनः प्लुत किम् अस्ति इति अस्माभिः ज्ञायते, किन्तु अयं प्रगृह्य अंशः अस्माकं कृते नूतनांशः अस्ति खलु। प्रगृह्यः इतः पूर्वं नागतः खलु। अस्तु, नागतः खलु। तर्हि अस्य प्रगृह्य विषये बहूनि सूत्राणि अग्रे आयास्यन्ति। कस्य प्रगृह्य संज्ञा भवति इति वक्तुं बहूनि सूत्राणि आयास्यन्ति इदानीम्। अस्तु, कस्य कस्य प्रगृह्य संज्ञा भवति, किन्तु अस्याः संज्ञायाः कार्यम् इदानीं दर्शयन्ति। कस्याः प्रगृह्य संज्ञा भवति, कस्य कस्य प्रगृह्य संज्ञा भवति इति अनन्तरं ज्ञास्यामः, किन्तु इदानीं सूत्रं किं वदति इति पठामः, किञ्चित् अवगच्छामः। तर्हि अत्र प्लुतश्च प्रगृह्याश्च इति प्लुतप्रगृह्याः। अस्तु, पुनः अचि इति पदमस्ति, सप्तम्यन्तं पदमस्ति, अतः अचि परे अपेक्षितमस्ति। अस्तु, अचि परे इति अस्य अर्थः वक्तुं शक्यते। पश्यन्तु इदानीम् अत्र प्रकृत्यान्तः पादं यथा पूर्वम् आगतम् आसीत् खलु, प्रकृत्यान्तः पादम् इति सूत्रं सर्वत्र विभाषागो इत्यत्रापि इतः एव अस्माभिः प्रकृत्या इत्यस्य अनुवृत्तिः कृता आसीत्। केन सूत्रेण? प्रकृत्यान्तः पादमप्यपरे।
इति किन्तु या स्थितिः अत्र दीयते तत्र प्रकृतिभावः भवति। कुतः इति चेत् प्रकृत्यान्तः पादमव्यपरे इति सूत्रेण प्रकृत्या इति पदं तत्र अनुवर्तते। पुनः पश्यामः प्लुतश्च प्रगृह्याश्च अचिपरे प्रकृत्या भवन्ति इत्युक्ते प्रकृतिभावः भवति तस्य तदा कथं नित्यम् इति उक्तम्। नित्यम् इत्युक्तं नित्यम् इत्युक्ते सति अस्य विधेः वैकल्पिकत्वं नास्ति इति आयाति। इत्युक्ते पश्यामः इदानीम् एतद् वदति अत्र प्लुतसंज्ञा भवतु, प्लुतसंज्ञकः भवतु, पुनः प्रगृह्यसंज्ञकः भवतु। एतदनन्तरं यदि अच् प्रत्याहारस्थवर्णः अस्ति चेत् प्रकृत्या भविष्यति इत्युक्ते प्रकृतिभावः भविष्यति। प्रकृतिवद् एव स्थास्यति इति अस्य अर्थः। अतः प्रकृतिवद् एव स्थास्यति इत्युक्ते यथा लिखितं तथा एव, यथा उक्तं तथा एव भवति, तत्र सन्धिकार्यं न जायत एव। अतः एतदेव अस्माकम् अयमेव सूत्रार्थः आगच्छति। प्लुतश्च प्रगृह्याश्च इत्युक्ते प्लुतप्रगृह्याः अचिपरे नित्यं प्रकृतिवद् भवन्ति इति अस्य अर्थः आयाति। अस्तु, नित्यम् इत्युक्ते अत्र वैकल्पिकत्वं नास्ति एव। तत्र दूराद्धूते च इत्यत्र अस्माभिः प्लुतस्य वैकल्पिकत्वं दृष्टं खलु, किन्तु यदा प्लुत भविष्यति तदा अचिपरे नित्यम् एव प्रकृतिवद् भावः भविष्यत्येव इत्येव अस्य सूत्रस्य अर्थः अस्ति। एतत् किं करोति? प्रकृतिभावं विदधाति। अस्य उदाहरणम् एतस्य अर्थं पश्यामः पूर्वं। प्लुतप्रगृह्या अचि नित्यम् इति लिखितं, पुनः लिखितम् एते अचिपरे। एते इत्यस्य को अर्थः? प्लुतश्च पुनः प्रगृह्याश्च। प्लुतसंज्ञा एकस्यैव भवति खलु, ऊकालसदृशम् उच्चारणकाले यस्य तस्य प्लुतसंज्ञा क्रियते। अतः प्लुतसंज्ञा विधायकम् एकमेव सूत्रम्। प्लुतसंज्ञा त्रिमात्रिकस्य भवति इति निश्चितम्, अतः प्लुत इति एकं दत्तम्। पुनः प्रगृह्याः किमस्ति? प्रगृह्यसंज्ञकाः बहवः सन्ति, अतः प्रगृह्याः इति उक्तम्। अस्तु, अतः बहुवचनमस्ति, एकं प्लुत एकः अस्ति, पुनः प्रगृह्याः सन्ति, प्रगृह्याः बहवः, अतः एते इति उक्तं बहुवचने। एते अचि, अचि इत्युक्ते अचिपरे इति अवगन्तव्यम्। प्रकृत्या स्युः इत्युक्ते प्रकृतिवद् स्युः। प्रकृत्या इति प्रकृत्या अन्तः पादमव्यपरे इति सूत्रात् आगच्छति प्रकृत्या इति पदम्। प्रकृत्या स्युः। पुनः अस्य उदाहरणं दत्तं, पश्यन्तु। एतद् अस्माभिः चर्चितम् इदानीमेव। आगच्छ कृष्णा, अत्र गौश्चरति। गौश्चरति। एतद् भिन्नं वाक्यमस्ति, पुनः एतद् भिन्नं वाक्यमस्ति। अस्तु, पुनः एतद् वाक्यं दूरात् धूते, दूरात् सम्बोधने एतद् वाक्यमस्ति इति अस्माभिः इदानीमेव चर्चितम्। अतः अत्र प्लुतत्वं क्रियते। कस्य प्लुतत्वं कस्य भवति? वाक्यस्य तेः भवति। अस्तु, पुनः अस्य प्लुतत्वं पुनः दूरात् यदा प्लुतत्वं क्रियते तदा अत्र गौश्चरति इति भिन्नं वाक्यं यदा युज्यते तदा अत्र सन्धिकार्यं न भविष्यत्येव। किमर्थं न भविष्यति? किं सूत्रं वदति यत् अत्र सन्धिकार्यं न भविष्यति इति? केन सूत्रेण उच्यते? प्लुतप्रगृह्या अचिनित्यम् इति सूत्रम् इदानीम् आगच्छति। यदा प्लुतत्वं क्रियते तदा एतत् सूत्रम् आगच्छति यत् अत्र सन्धिकार्यं मास्तु। अस्तु, यतोहि अत्र प्लुत वर्तते। प्लुत इत्येतदनन्तरं यदा अच् भवति तदा नित्यम् एव प्रकृतिभावः। अस्तु, अतः नित्यम् एव प्रकृतिभावः एव तिष्ठति। किन्तु अत्र प्लुतत्वविषये वैकल्पिकत्वम् अस्ति खलु दूराद्धूते च इत्यनेन। अतः प्लुतस्य वैकल्पिकत्वं एतस्य वैकल्पिकत्वं भवितुम् अर्हति, किन्तु यदा
एकम् अस्माभिः चार्ट् निर्मातव्यं तत्र स्पष्टतया लेखनीय कस्य कस्य प्रगृह्यसंज्ञा भवति येन अस्माकं प्रक्रियाविषये त्रुटिः मा भवतु इति। तर्हि प्रगृह्यसंज्ञाविधायकम् एकं सूत्रम् अत्र आगच्छति, एकं चर्चयामः पुनः त्यजामः। अग्रिमं सूत्रं यद् अस्ति तत्र प्रगृह्यसंज्ञाविधायकम् अस्ति। कीदृशम् अस्ति? प्रगृह्यसंज्ञाविधायकं सूत्रमस्ति। किं सूत्रमस्ति? ईदूदे द्विवचनं प्रगृह्यम्। ईदूदे द्विवचनं प्रगृह्यम्। एतत् स्पष्टमस्ति प्रगृह्यम्। अस्तु, प्रगृह्यम्। अत्र प्रगृह्यम् इति संज्ञाखण्डः अस्ति, पुनः ईदूदे द्विवचनम् इति अस्माकं संज्ञिखण्डः अस्ति। अतः अस्य विचारः अपेक्षितः। अत्र एतदपि समस्तं पदं भवति। अत्र ईत् च ऊत् च एत् च। अस्तु, ईदूदेत् पुनः द्विवचनम् इति पदमस्ति। अत्रापि अस्मिन् पदे ईदूदेत् इति यत् पदमस्ति तद् विशेषणपदमस्ति, पुनः द्विवचनं विशेष्यांशः अस्ति। अत्र पश्यामः, किञ्चित् सावधानतया पश्यन्तु। एतत् विशेषणं भवति। अस्तु, पुनः अयं विशेष्यः। अतः विशेषणम् अस्ति चेत् येन विधिस्तदन्तस्य इति सूत्रम् आगच्छति। पुनः विशेषणं कस्य बोधकः भवति? तदन्तस्य बोधकं भवति। अतः ईदन्तम् ऊदन्तम् एदन्तं च द्विवचनम् इति अस्य अर्थः आगच्छति। अस्तु, ईदन्तम् ऊदन्तम् एदन्तं च द्विवचनं प्रगृह्यसंज्ञकं भवति इति अस्य अर्थः आगच्छति। पुनः ईदन्तम् इत्युक्ते चेत् अत्र तपरकरणं यदस्ति तत् स्पष्टप्रतिपत्तये अस्ति केवलं। किमर्थम् इति चेत् अत्र ईकारः अस्ति। अस्तु, ईकारेण सवर्णस्य ग्रहणं न भवत्येव। विधीयमानम् अस्ति, अविधीयमानं वा? किमर्थं न भवति? कश्चन वक्तुम् अर्हति? अत्र तपरः नास्ति, तथापि वदन्तु। यदि ई इति स्वतन्त्र अस्ति चेत् अयं सवर्णस्य ग्राहकं नास्ति। आम्, किमर्थं नास्ति? तर्हि अविधीयमानः ईकारः वर्तते, तथापि सवर्णस्य ग्राहकः नास्ति। कश्चन चिन्तयित्वा वक्तुं शक्नोति? अनुदित सवर्णस्य च प्रत्ययः किं वदति? एतस्य अर्थः कः? और उदित का प्रत्ययस्य अन्ते उदित सवर्णग्राहकं भवति। अविधीयमानः अण् उदित च। तर्हि अत्र अण् प्रत्याहारः अस्ति। अण् प्रत्याहारे दीर्घ ईकारः अस्ति वा? इदानीं पश्यन्तु, दीर्घ ईकारः तत्र कदा आगच्छति इत्युक्ते अण्कथनेन दीर्घ ईकारः किमर्थम् आगच्छति? अनुदित सवर्णस्य च प्रत्यय इति सूत्रबलेन। किन्तु अनुदित सवर्णस्य कदा प्रवर्तते? यदा इकारः अस्ति। अविधीयमानः इकारः सवर्णस्य ग्राहकः भवति, किन्तु अयम् अविधीयमानः ईकारः अस्ति। ईकारः तु अण् प्रत्याहारे नास्ति खलु? वर्णसमाम्नाये दीर्घस्य पाठः तु नास्त्येव। अस्तु, अतः दीर्घ ईकारस्य वर्णसमाम्नाये पाठः नास्ति चेत् अनुदित सवर्णस्य इत्यस्य प्रवृत्तिः न भवति। प्रत्याहारे तु ई वर्णः अस्ति एव। इकार ह्रस्व इकारः अस्ति खलु? पश्यन्तु, अयं ह्रस्व इकारः अस्ति। अनुदित सवर्णस्य यदा यदि इति उक्तम् अभविष्यत् तर्हि अनुदित सवर्णस्य च प्रत्यय इति सूत्रम् आगच्छेत्। वदेत् अविधीयमानः इकारः सवर्णस्य ग्राहकः भवति।
ग्रहणम् इकारेण भविष्यति, किन्तु ईकारः यदि अविधीयमानः अस्ति चेत् तत्र अणुदित् इत्यस्य विषयः अस्ति वा? अयं तु अण् वर्तते, अतः अविधीयमानः अण् अस्ति, किन्तु अयं साक्षात्तया अण् प्रत्याहारे अस्ति वा? आम्, एतत् किम् अस्ति, किञ्चित् कश्चन विचारः अत्र करणीयः। अस्तु, हाँ, अस्तु, एतत् कश्चन अतिरिक्तः विषयः इदानीं चर्च्यते, कक्षाम् अत्रैव समापयामः, श्वः चर्चयिष्यामः। एषः विषयः किन्तु चर्च्यते अत्र, पश्यन्तु, अणुदित् सवर्णस्य, यतोहि कुत्रापि अस्माकं संशयः मा भवतु, एतदर्थम् एतत् ज्ञेयम्। अणुदित् सवर्णस्य च प्रत्ययः किं वदति? अविधीयमानः अण्, अ इ उ। अत्र अण् कुतः गृह्यते इत्युक्ते वदन्तु, अणुदित् सवर्णस्य च प्रत्ययः इत्यत्र अण् इत्यस्य ग्रहणं पूर्वनकारेण परनकारेण वा? परनकारेण। अ इ उ रि ए ओ ऐ औ पुनः ह य भ र ल, एते भवन्ति अण् खलु? तर्हि एते यदा अविधीयमानाः, अस्तु, एतत् मार्जयन्तु, एते यदा अविधीयमानाः तर्हि एव सवर्णस्य ग्राहकाः भविष्यन्ति। सवर्णस्य ग्रहणं चेत् अयमपि 18, अयमपि 18, अयम् 18, एवं कृत्वा भेदस्य ग्राहकाः भवन्ति। किन्तु अत्र किम् अस्ति? ईत् इति अविधीयमानः अस्ति। ईत् इति अविधीयमानः। अस्तु, अत्र तपर्करणं नास्ति, अपि तु असन्देहार्थम् इदम् इति उक्तम्। ई अविधीयमानः अस्ति। एतेषु ई इति आगतं वा क्वचित्? नास्ति खलु? अतः अविधीयमान ई अपि सवर्णस्य ग्राहकः कथं भविष्यति? अविधीयमानः यदा इकारः चेत् सवर्णस्य ग्राहकः, तेन दीर्घ ईकारस्य ग्रहणं भविष्यति, प्लुत ईकारस्य च ग्रहणं भविष्यति। किन्तु यदा अविधीयमानः दीर्घः चेत् तस्य तु वर्णसमाम्नाय पाठः एव नास्ति। अतः सः तु सवर्णस्य ग्राहकः न भविष्यति खलु? एषः विषयः आसीत्। बहु जटिलः विषयः नास्ति, तथापि एतद् अस्माभिः ज्ञेयम्। अस्तु, अग्रे आं वदन्तु। यदि अविधीयमानः दीर्घ उकारः अस्ति चेदपि सवर्णस्य ग्राहकः न भविष्यति।